श्रीनारायणहृदयस्तोत्रम् ॐ अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गौ ऋषिः अनुष्टुप्छन्दः श्रीलक्ष्मीनारायणो देवता श्रीलक्ष्मीनारायणप्रीत्यर्थं जपे विनियोगः करन्यासः ॐ नारायणः परं ज्योति ऋत्यङ्गुष्ठाभ्यां नमः ॐ नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः ॐ नारायणः परो देव इति मध्यमाभ्यां नमः ॐ नारायणः परं धामेति अनामिकाभ्यां नमः ॐ नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः ॐ विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः एवं हृदयविन्यासः ध्यानम् ओददादित्यसङ्गाक्षं पीतवाससमुच्युतं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं ॐ नमो भगवते नारायणाय इति मन्त्रं जपेत् श्रीमन्नारायणो ज्योति ज्योतिरात्मानारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षं नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाच्छिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणं तेजस् चन्द्रो नारायणं महः बहिर्नारायणः साक्षन्नरायण नमोऽस्तु ते नारायणः उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सर्व सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते नारायणत्वमेवासि नारायणहृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव धर्मार्थकारिणी त्वमेवेतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता न तदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत्सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेकाङ्ग्यो दयालूनाम त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्रजगत्त्रये त्वयाप्यहं न दयालुता आमयो वा न सृष्टश्चेत् दोसध्यवृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्रपापेभ्यस्त्राता मे जगति तले त्वमेव माता पिता त्वमेव त्वमेव बन्धुस्सखा त्वमेव त्वमेव विद्या गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव दे� प्रार्थना प्रार्थनादशकं चैव मूलाष्टकम् अथापि वा यः पठेद् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयम् सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकम् स्तोत्रम् यदि चैतद्विनाशकृत् तत्सर्वं निष्फलम् प्रोक्तं लक्ष्मीः एतत् एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकम् स्तोत्रं तथा नारायणात्मकम् जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये दिवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत्प्रकाशितम् तद्वज्जपादिकं कुर्यादेतत्सङ्कलितं शुभं स सर्वकामममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत्सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधी यत्रेतत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतप्रेतपिशाञ्चाश्च वेतालन्नाश्चेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत्साधयेत्सुधीर् गोपनात्साधनाल्लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणपरो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाच्छिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणं तेजस् चन्द्रो नारायणं मह बहिर्नारायणः साक्षान्नारायण नमोऽस्तु ते नारायणः उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोस्तु ते नारायणत्वमेवासि नारायणहृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनम् नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव धर्मार्थकारिणि त्वमेवेतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता न तदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत्सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेकाङ्ग्यो दयालूनाम त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्रजगत्त्रये त्वयाप्यहं न सृष्टेश्चन्नशात्तव दयालुता आमयो वा न सृष्टश्चेत् दोसझवृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्रपापेभ्यस्त्राता मे तले त्वमेव माताश्च पिता त्वमेव त्वमेव बन्धुस्सशकात्वमेव त्वमेव त्वमेव विद्या विद्यागुरुस्त्वमेव त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकं मथापि वा यः पठेद् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः एतत् एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरम् लक्ष्मीहृदयकं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये दिवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत्प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकामममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत्साधयेत् सुधी यत्रेतत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाञ्चाश्च वेतालन्नाश्चेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत्साधयेत्सुधीः गोपनात्साधनाल्लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षन् नारायण नमोऽस्तु ते नारायणाद नारायणाद्विधिर्जातो जातो जातो नारायणाच्छिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणं तेजस् चन्द्रो नारायणं मह बहिर्नारायणः साक्षन्नारायण नमोऽस्तु ते नारायणः उपास्यः स्याद् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तु ते नारायणत्वमेवासि नारायणहृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां धृत्वा जपामि जनपावनम् नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्त्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव धर्मार्थकारिणि त्वमेवेतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्राता न तदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो पापिनामहमेकाङ्ग्यो दयालूनाम त्वमग्रणी दयनीयो मदन्योऽस्ति तव जगत्रये त्वयाप्यहं न सृष्टेश्चन्नशात्तव दयालुता आमयो वा न सृष्टश्चेत् दोसस्य वृथोदयः पापसङ्घपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोत्रपापेभ्यस्त्राता मे तले त्वमेव माता पिता त्वमेव त्वमेव बन्धुसशशका त्वमेव त्वमेव विद्या गुरुस्त्वमेव त्वमेव सर्वं मम देवदेव दशकं देव, चैव मूलाष्टकं मथापि वा यः पठेद् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः सर्वतः एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरम् लक्ष्मीहृदयकं स्तोत्रं जपे नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये दिवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत्प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकामममाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत्सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीर्यत्रेतत्पुस्तकं तिष्ठेल्लक्ष्मीनारायणात्मकं भूतप्रेतपिशाञ्चाश्च वेतालन्नाश्चेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत्पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत्साधयेत्सुधीः गोपनात्साधनाल्लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते